Rigved Samhita, the Purushasukta. This section culminates in a vision of the cosmos arising from the primordial being, Purusha. His sacrifice is described as the origin of all that exists, from the sun and moon to the animals and human society. The moon came from his mind, the sun from his eye, and the wind from his breath. This is an account of differentiation from a singular source, where the universe is the distributed form of the primordial one. It also presents the divisions of society as part of the order emerging from this first sacrifice. All subsequent rituals follow the pattern established at the very beginning. Rigveda ಸಂಹಿತ, ಪುರುಷ ಸೂಕ್ತ, ಬ್ರಹ್ಮಾಂಡೀಯ ದರ್ಶನ. ಈಗ ದೃಷ್ಟಿಯು ಅದರ ಅಂತಿಮ ವಿಸ್ತಾರವನ್ನು ತಲುಪುತ್ತದೆ. ಇಲ್ಲಿ ಬ್ರಹ್ಮಾಂಡವು ಅನೇಕ ಬಿಡಿಭಾಗಗಳಾಗಿ ಅಲ್ಲ, ಬದಲಿಗೆ ಒಂದೇ ಒಂದು ದಿವ್ಯ ಅಸ್ತಿತ್ವವಾಗಿ ಪ್ರಕಟವಾಗುತ್ತದೆ. ನಾವು ಈಗ ಪುರುಷ ಸೂಕ್ತವನ್ನು ತಲುಪುತ್ತಿದ್ದೇವೆ. ಇಲ್ಲಿ ಎಲ್ಲಾ ಭೇದಗಳು ಒಂದೇ ಅನಂತ ದಿವ್ಯ ವ್ಯಕ್ತಿಯೊಳಗೆ ಕರಗುತ್ತವೆ. ಆ ಮಹಾಪುರುಷನ ದೇಹದಿಂದಲೇ ಇಡೀ ಬ್ರಹ್ಮಾಂಡವು ಜನಿಸುತ್ತದೆ. ಅವರ ಅಸ್ತಿತ್ವದಲ್ಲಿಯೇ ಅದು ವಿಶ್ರಾಂತಿ ಪಡೆಯುತ್ತದೆ ಮತ್ತು ಅಂತಿಮವಾಗಿ ಅವರ ಸಾರಕ್ಕೆ ಮರಳುತ್ತದೆ. ಇಲ್ಲಿನ ಸ್ತೋತ್ರಗಳು ಕಲ್ಪನಾತೀತವಾದದ್ದನ್ನು ವರ್ಣಿಸುತ್ತವೆ. ಸೂರ್ಯದೇವನವರು ಮತ್ತು ಚಂದ್ರದೇವನವರು ಆ ಪುರುಷನ ಕಣ್ಣುಗಳು, ಆಕಾಶವು ಅವರ ಶಿರ, ಭೂಮಿಯು ಅವರ ಪಾದಗಳು ಮತ್ತು ಪ್ರಚಂಡ ವಾಯುವು ಅವರ ಉಸಿರು. ಸ್ವರ್ಗ, ಅಂತರಿಕ್ಷ ಮತ್ತು ಭೂಮಿ ಎಂಬ ಮೂರು ಲೋಕಗಳು ಅವರಲ್ಲೇ ಅಡಕವಾಗಿವೆ. ಸಕಲ ದೇವತೆಗಳು, ಸಕಲ ಜೀವಿಗಳು, ಭೂತ, ವರ್ತಮಾನ, ಭವಿಷ್ಯತ್ ಎಂಬ ಸರ್ವ ಕಾಲ ಮತ್ತು ದೇಶಗಳು ಈ ಅನಂತಪೂರ್ಣದ ಒಂದು ಸಣ್ಣ ಭಾಗ ಮಾತ್ರ. ಇದು ಯಾವುದೋ ದೂರದ ದೇವತೆ ಅಲ್ಲ, ಇದು ಸ್ವತಃ ಅಸ್ತಿತ್ವವೇ ಮೂರ್ತರೂಪವಾಗಿರುವುದು. ಬ್ರಹ್ಮಾಂಡೀಯ ಪುರುಷನವರು ಅತೀಂದ್ರಿಯರು, ಅಂದರೆ ರೂಪದಿಂದಾಚೆಗಿರುವವರು, ಮತ್ತು ಅಂತರ್ನಿಹಿತರು, ಅಂದರೆ ಪ್ರತಿ ಅಣುವಿನಲ್ಲೂ ಇರುವವರು. ಇವರು ಏಕಕಾಲದಲ್ಲಿ ಯಜ್ಞವೂ ಹೌದು, ಯಜ್ಞವನ್ನು ಮಾಡುವ ಯಜಮಾನನೂ ಹೌದು ಮತ್ತು ಅಗ್ನಿಗೆ ಸಲ್ಲಿಸುವ ನೈವೇದ್ಯವೂ ಹೌದು. ಇವರು ಸಾಧಕನೂ ಹೌದು ಮತ್ತು ಅನ್ವೇಷಿತ ಸತ್ಯವೂ ಹೌದು. ಆಧ್ಯಾತ್ಮಿಕ ಮಟ್ಟದಲ್ಲಿ ಈ ದರ್ಶನವು ಅವಿಭಕ್ತತೆಯ ಅರಿವನ್ನು ಮೂಡಿಸುತ್ತದೆ. ಸಾಧಕರು ಬ್ರಹ್ಮಾಂಡವನ್ನು ಹೊರಗಿನ ವಸ್ತುವಾಗಲ್ಲ, ಬದಲಿಗೆ ದಿವ್ಯತೆಯ ಪ್ರತ್ಯಕ್ಷ ದೇಹವಾಗಿ ನೋಡಲು ಕಲಿಯುತ್ತಾರೆ. ಪ್ರತಿಯೊಬ್ಬರೂ ತಮ್ಮನ್ನು ಪವಿತ್ರ ಜೀವಿಯ ಒಂದು ಜಾಗೃತ ಭಾಗವಾಗಿ ಕಾಣುತ್ತಾರೆ. ಜಗತ್ತಿನ ಪ್ರತಿ ಮುಖವು ಅವರ ಮುಖವೇ ಆಗಿದೆ ಮತ್ತು ಪ್ರತಿ ಹೃದಯದ ಬಡಿತವೂ ಅವರ ಜೀವನವೇ ಆಗಿದೆ. ಈ ಯಾತ್ರೆಯು ಇನ್ನು ಮುಂದೆ ಯಾವುದೋ ದೂರದ ಗುರಿಯನ್ನು ತಲುಪುವ ಪ್ರಯತ್ನವಲ್ಲ, ಬದಲಿಗೆ ಈಗಾಗಲೇ ಪೂರ್ಣವಾಗಿರುವ ಸತ್ಯದೊಳಗೆ ಜಾಗೃತವಾಗುವ ಕ್ರಿಯೆ. ಹೀಗೆ ಮಾರ್ಗವು ಆತ್ಮಾನುಸಂಧಾನದಲ್ಲಿ ಪರಾಕಾಷ್ಠೆಗೆ ಏರುತ್ತದೆ. ನೀವು ಕೇವಲ ದೂರದಿಂದ ಉಪಾಸನೆ ಮಾಡಲು ಮಾತ್ರವಲ್ಲ, ಈ ಬ್ರಹ್ಮಾಂಡೀಯ ಅಸ್ತಿತ್ವದೊಳಗೆ ನಿಮ್ಮ ಸ್ವಂತ ಅಸ್ತಿತ್ವವನ್ನು ಗುರುತಿಸಲು ಇಲ್ಲಿ ಆಹ್ವಾನಿತರಾಗಿದ್ದೀರಿ. ನಿಮ್ಮ ಉಸಿರನ್ನು ಅವರ ಉಸಿರಾಗಿ ಮತ್ತು ನಿಮ್ಮ ಚೇತನವನ್ನು ಅವರ ಸಾಗರದ ಒಂದು ಅಲೆಯಾಗಿ ನೋಡಲು ಇದು ಪ್ರೇರೇಪಿಸುತ್ತದೆ. ಅನಂತ ಮತ್ತು ಶಾಶ್ವತತೆಯ ಸರ್ಪದ ಮೇಲೆ ಯೋಗನಿದ್ರೆಯಲ್ಲಿ ವಿಶ್ರಾಂತಿ ಪಡೆಯುತ್ತಿರುವ ನಾರಾಯಣನವರ ರೂಪವನ್ನು ದರ್ಶಿಸಿರಿ. ನೀವು ಕಾಣುತ್ತಿರುವುದು ಕೇವಲ ಒಂದು ಚಿತ್ರವಲ್ಲ, ಅದು ಸದಾ ನಿಮ್ಮನ್ನು ಧರಿಸಿರುವ ಸತ್ಯದ ಪ್ರತಿರೂಪ. ಈ ದರ್ಶನದಲ್ಲಿ ಅನ್ಯ ಎಂಬುದು ಯಾವುದೂ ಇಲ್ಲ. ಎಲ್ಲವೂ ಆ ಪುರುಷನೇ ಆಗಿದ್ದಾರೆ ಮತ್ತು ನೀವು ಕೂಡ ಆ ಪುರುಷನದೇ ಒಂದು ಕಿಡಿ, ಅಂದರೆ ತತ್ ತ್ವಂ ಅಸಿ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಬೃಹಸ್ಪತೆ ಪ್ರಥಮಂ ವಾಚೋ ಅಗ್ರಂ ಯತ್ಪ್ರೈರತನಾಮಧೇಯಂ ದಧಾನಾಃ ಯದೇಷಾಂ ಶ್ರೇಷ್ಠಂ ಯದಧಿಪ್ರಮಾಸೀತ್ ಪ್ರೇಣಾದದೇಷಾಂ ನಿಹಿತಂ ಗುಹಾಭಿಃ ಸಕ್ತೋಮಿವ ಪುನಃ ಪುನಂತೋ ಯತ್ರ ಧೀರಾ ಮನಸಾ ವಾಚಮಕ್ರತ ಅತ್ರಾಸಖಾಯಃ ಸಖ್ಯಾನಿ ಜಾನತೆ ಭದ್ರೈರಾಂ ಲಕ್ಷ್ಮೀರ್ನಿಹಿತಾಧಿವಾಚಿ ಯಜ್ಞೇನ ವಾಚಃ ಪದವೀಯಮಾಯಂತಾಮನ್ವವಿಂದನ್ ಋಷಿಷು ಪ್ರವಿಷ್ಟಾಂ. तामाभृत्याव्यदधः पुरुत्रा ताम् सप्तरेभा अभिसन्नावन्ते। उतत्वः पश्यन्न ददर्शवाचमुतत्वः शृण्वन्न शृणोत्येनाम्। उतत्वस्मै तन्वा अम्बिसस्रे जायेव पत्यमुशती सुवासाः। उतत्वम् सख्ये स्थिरवीतमाहुर्नैनम् यन्वञ्च विवादीनेषु। अधेन्वाचरति माययैषवाचम् शुश्रुवाम् अफलामा पुष्पाम्। यस्तित्याज सचिविधम् सखायम् न तस्य वाच्यपि भागो अस्ति। यदीम् शृणोत्यलकम् शृणोति न हि प्रवेद सुकृतस्य पन्थाम्। अक्षण्वन्तः कर्णवन्तः सखायो मनोजवेष्वसमा बभूवुः। आजघ्नाद उपकक्षाद उत्वे भस्नात्वा उत्वे ददृश्रे। हृदा दष्टेषु मनसो जवेषु यद्ब्राह्मणाः संयजन्ते सखायः। अत्राह त्वम् विजाहुर्वेद्याभिरोह ब्रह्माणो विचरन्तु त्वे। इमे येनार्वाङ्गपरश्चरन्ति न ब्राह्मणासो न सुतेकरासः। तये वाचमधिपत्य पापया श्रीस्तन्त्रम् तन्वते अप्रजज्ञयः। सर्वे नन्दन्ति यशसागतेन सभासाहेन सख्या सखायः। किल्बिषस्मृत्वे दुर्निर्हेषामरम् हितो भवति वाजीनाय। ऋतान्तः पोषमास्ते पुष्पान् गायत्रन्तो गायति सक्वरीषु। ब्रह्मा त्वो वदति जातविद्याम् यज्ञस्य मात्राम् विमीमीत उत्वः। देवानानुभजञ्जाना प्रवोचामविमल्ययाः। उक्थेषु दस्यमानेषु यः पश्चादुत्तरे युगे। ब्रह्मणस्पतिरेतासङ्कर्माराजिवाधमत्। देवानाम् पूर्वे युगे स तत्सदा जायत। देवानाम् युगे प्रथमे स तत्सदा जायत। तदा सा अन्वजायन्त तदुत्तानपदस्पति। भूर्जज्ञवुत्तानपदो भुव आसा अजायन्त। अदितेर्दक्षो अजायत दक्षाद्वदितिः अदितिर्यजनिष्टदक्षया दुहिता तव। ताम् देवा अन्वजायन्त भद्रामृतबन्धवः। यद्देवा अधस्व निले सुसंरब्धा अधिष्ठत। अत्राह भो नृत्यतामिव तीव्रो रेणुरपायत। यद्देवा यदयो यथा भुवनान्यपिन्वत। अत्रा समुद्रागूढमासूर्यमजभर्तन। अष्टौ पुत्रासो अदितेर्ये जातास्तन्वा अस्परि। देवान् उपप्रैः सप्तभिः परामार्ताण्डमास्यत्। सप्तभिः पुत्रैरदितिरुपप्रैः पूर्व्यम् युगम्। प्रजायै मृत्यवे त्वत्पुनर्मार्ताण्डमाभरत्। जनिष्ठा उग्रः सहसेतुराजमन्द्रवोजिष्ठो बहुलाधीमानः। अवर्धन्निन्द्रम् मरुतश्चिदत्र माता यद्वीरम् दधनद्धनिष्ठा। गृहोरिषत्ता वृसनीचिदेवैः पुरुषंसेन वावृधुष्ट इन्द्रम्। अभिवृते पतामहापदेन भान्तात् प्रापित्वादुदारन्दगर्भाः। विश्वादेपादा प्रयज्जिघास्य वर्धन्वादाः उदये चितत्र। त्वमिन्द्रधाराभृगान् सहस्रमासन्दधिषे अस्मिनावृत्याः। समानातो निरुपायासि यज्ञमाना सत्या सख्याय वक्षि। वसाव्यामिन्द्रधारयः सहस्राश्विना सूरदधुर्मखानि। मन्दमानऋतादधि प्रजायै सखीभिरिन्द्रायिभिरेभिरर्थम्। आभिर्हिमाया उपदस्युमागान्निरप्रतम्रावपत्तमांसि सनामानादिद्वदयोऽन्यस्मा अवाहन्निन्द्र उषसो यथानाः विश्वैरागच्छस्वशीभिर्निकामैः साकम् प्रतिष्ठा हृद्या जगन्ध सञ्जगन्धनमोचिम्मखस्यम् दासम् गृह्णानरिषाये विमायम् पञ्चगर्थमनवेस्योनान् पथो देवत्राञ्जसेवजानान् त्वमेतानि पप्रिषे विनामेशान इन्द्रदधिषेकभस्तौ अनुत्वा देवाश्रवसामदन्त्युपरि बुध्नान् वनिनश्चकर्थ चक्रम् यदस्यात्त्वानिषत्तमुदो तदस्मै मद्विच्छच्छद्यात् पृथिव्यामदीषधम् यदोधः पयोगोष्वदधावोषधीषु अस्वादियायेति यद्वदन्त्योजसो जातमुदमन्ययेनम् मन्योरीयाय हन्येषु तस्थौ यतः प्रजज्ञेन्द्रो अस्य वेद वयस्सुपर्णा उपसेदिन्द्रम् प्रियमे धारिषयो नाधमानाः अपध्वान्तमोर्हि पूर्धिचक्षुर्मुमुध्या अस्मान्निधयेव बद्धान् वसूनाम् वाचकृषय्यक्षन्धिया वा यज्ञैर्वारोदस्योः अर्वन्तो वाजेन इमन्तः साधो वनम् वाजे शुश्रुणम् शुश्रुतोधुः हवाजेषामसूरो नक्षसद्याम् श्रवस्य दामनसानिं स कक्षाम् चक्षानायत्र सुविताय देवाद्यौर्नवारेभिः कृणवन्तस्वैः इयमेषामृतानाङ्गी सर्वदा दाये कृपणन्तरत्नम् धियम् च यज्ञम् च साधम् तस्तेनो धान्तु वसव्या अमलानि आदत्त इन्द्रायवः पलन्ताभियपूर्वम् गोमन्तम् त्रिवृत्सान् सकृत्वा अय्ये पूर्वपुत्राम् महीम् सहस्रधाराम् बृहतीम् दुदुक्षणन् सजीवयिन्द्रमवसे गणध्वमनानतम् दमयन्तम् पृथन्योन् भुक्षणम् मघवानम् सुवृत्तिम् भर्तायो वज्रम् नर्यम् पुरुक्षुः यद्भावानपुरुषम् पुराकालावृत्रहेन्द्रो नामान्यप्राह अचेयप्रासहस्पतिष्पान्यदीमुष्पतिकर्तवेकरत्तत्। प्रसुवा आपो महिमानमुत्तमम् काविर्वोचादिसदने विवस्वतः प्रसप्तसप्तत्रेधागिचक्रमप्रसृत्वारीणामतिसिन्धुरोजसा प्रतेरदद्वरुणो जातवे पथः सिन्धो यद्वाजाम् अभ्यद्रमस्त्वम् भूम्याधिप्रवदायासि सानूनायदेषामग्रम् जगतामिरज्यसि दिविस्वनाय ददे भूम्योपर्यनन्तम् दुष्प्रमुदीयन्ति भानुना अभ्रादिव प्रस्थानयन्ति रष्टयस्यन्धर्गजेति वृषभो नरो अभित्वा सिन्धोऽसि सुमन्नमातरो भास्वा अर्षन्ति पयसेव धेनवाः राजेव युद्ध्वानयसि त्वमित्सुचौ यदा सामग्रम् प्रवता विनक्षसि। इमम् मे गङ्गे यमुने सरस्वति सुदृष्टोम् सजता परुष्ण्या अधिज्ञामरुद्रते विदस्वजार्जीकीये शृणुह्या सुषोमाया दृष्टामाया प्रथमम् जातवे सजोः सुसत्त्वा रसया स्वेत्यात्या त्वम् सिन्धो गुभया गोमतीम् क्रमम् मे हत्वा सरथम् याभिधीयसे विजीत्ये नीरसति महित्वा परित्रयांसि भरते रजांसि अदब्धा सिन्धोरपसामपस्तमा स्वानचित्रावपूषीव दर्शता। स्वस्ता सिन्धुः सुरथा सुवासा हिरण्ययी सुकृता वाजिनीवती ऊर्णावती युवतिः शीलमावत्युदाधीवस्ते दुभगा मधुवृधम् सुखम् रथम् युयुजे सिन्धुरश्विनम् तेन वाजम् सनिषदस्मिन्नाजौ महान्यस्य महिमापनस्य ते लब्धस्य स्वजातसो विरप्सिनाः। आवरञ्जसभूर्जाम्यग्निष्विन्द्रम् मरुतो रोदसी अनक्तन उभे यथा नो अहानी स चाभुवा सदस्ततो परिवस्यात बुद्धिता तदश्रेष्ठम् सवनम् सुनोदनात्यो न हस्तयतो अद्रिः सोदरि इदध्या अर्यो अभिभूतिपौंसम् महो राजे चित्तरुते यदर्वतः तदिध्यस्य सवनम् विवेरपो यथा पुरामनवे गातुमश्रेत् भो अन्नसिद्वाष्टे अश्वनिर्निजेमधरेष्वध्वराङ्गाधिश्रयोः अपारदरक्षतो भङ्गुरावदस्कभाजदनिर्वेतिम् सेददामातिम् आनोरयम् सर्ववीरम् दुनोदनदेवाव्यम् भरतश्लोकामद्रयः दिवस्थिता भौमावतरेभ्यो बिभ्रणादिदास्तापस्तरेभ्यः वायोस्थिता सोमारभस्तरेभ्योऽग्नेश्चेदर्यपितृकृत्तरेभ्यः भुरन्दो नो यशसस्तोत्वन्धसो ग्रावानो वाचा दिवितादिवित्मता नरो यत्र जगते काम्यम् मध्वा घोषयन्तोऽभितोऽभिधस्तुराः शृण्वन्ति सोमम् रथिरासो अग्रजो निरस्य रसम् कविषो दुहन्ति ते दुहन्त्यूधरुपसेतनायकम् नरो हव्यानमर्धयन्त आसभिः एतेन रस्वपसो अभूतनयेन्द्राय सुनथ सोममद्रयः वामम् वामम् वो दिव्याय धाम्ने वसु वसुवः पार्थिवाय सुन्वते। अभ्रपृषो न वाचा प्रूषा वसो हविष्मन्तो न यज्ञावीरानुराः समारोदन्न ब्रह्माणमर्गते गणमस्तोष्येषान्न शोभसे श्रिये मर्यासो अञ्जीन्द्रकृण्वत सुमारोदन्न पूर्वीरतिक्षपाः दिवस्पुत्रा सयेतानयेतिरादित्यासस्ते अक्रानवावृधो प्रिये दिवः पृथिव्यानवर्गणात्मनादिद्रे अभ्रान्न सूर्याः पाजस्वन्दो न वीराः परस्य वो रिसादसो न वर्याः अभिद्यवः युष्माकम् बुध्ने अपान्नयामानिविधर्यदिलमहीश्रधर्यति विश्वत्सुर्यज्ञो अर्वागयम् सुभप्रयस्वन्दो न सत्रा च आगत यूयम् धोर्षप्रयुजो न रश्मिभिर्ज्योतिष्मन्तो न भासाव्युष्टिषु सेनासो न श्रेयसो रिसादसप्रवासो न प्रसीदासः परिपृषाः प्रयद्वहद्धे मरुतः परागाद्यूयम् महः संवरणस्य वस्वाः इदानासो वसवोराध्यस्याराच्चिद्वेषस्तनुतर्यूयोत यबुदृजी यज्ञे अध्वरेष्ठामरुद्भ्यो न मानुषो ददासत् रेवत्सवयो दधते सुवीरम् स देवानामपि गोपीठे अस्तु ते यज्ञेषु यज्ञिया सभूमा आदित्येन नाम्ना सम्भविष्टाः तेनो बन्धुरथदोर्मनीषाम् महश्च यामन्नध्वरे च गानाः विप्रासो नमन्नाभिस्वाद्यो देवाभ्यो न यज्ञे स्वप्नासः राजा नो न चित्रासु सन्दृशाः क्षितीनाम् न मर्या अरेपसाः अग्निर्नये भ्राजसा रुक्मवक्षसो वातासो न स्वयुजः सद्यभूतयः। प्रज्ञातारो न ज्येष्ठाः सुनीतयस्तु शर्माणो न सोमारुतयते पादासो न येधुना योजिघत्नवोऽग्नीनाम् न जिह्वा विरोगिणाः वर्मन्वन्तो न योधाश्विमीवन्तः पितॄणाम् न संसाः सुरातयाः रथानान्न येरासनाभयोजिगीवांसो न सूरा अभिद्यवः हरेयवो न मर्याधृतपृषोभिस्वर्तारो अर्कन्न सुष्टुभाः अश्वासो न ये ज्येष्ठास आसवो दिधिषवो न रक्षः सुदानवः आपो न निर्णैरुदभिर्जिगत्नवो विश्वरूपा अङ्गीरसो न सामभिः रावानो न सूनयः सिन्धो मादर आदर्जिरासो अद्रयो न विश्वः शिशूलानक्रीडयस्सु मातरो महाग्रामो न यामन्नुदद्विषा उषसान्न केतवोऽध्वरश्रियस्व भञ्जवो नाञ्जभिर्व्यस्विदन् सिन्धवो न ययियो भ्राजदृष्टयः परावतो न योजनानि मिमिरे भारान्नो देवाः कृणुता सुरत्नानस्मान् स्तोत्रेन्मरुतो वा वृधानाः अधिस्तोत्रस्य सख्यस्य गातसनाद्धिवो रत्नधेयानि सन्ति। अपश्यमस्य महतो महित्वममर्त्यस्य मर्त्यासु भिक्षु नानाहनो विभृते सम्भरेते असिन्वती वत्सति भूर्यत्तः गुहाशिरो निगीतमृधकक्षी असुन्वन्नत्य जिह्वयावनानि अत्रान्यस्मै पद्भिः सम्भरञ्जुत्तानहस्तानमसाधि भिक्षु प्रमादः प्रातरम् गुह्यमिच्छन् कुमारो न वीरुधः सर्पदुर्वीः सदन्न पक्वमविदच्छुदन्तम् ऋक्वांसम् रिप उपस्थे अन्तः तद्वामृतम् रोदसी प्रब्रवीमिराजमानो मातरा गर्भो अत्ति नाहम् देवस्य मर्त्यस्तिकेताग्निरङ्गविचेताः सप्रचेताः यो अस्मान्नम् दृष्ट्वा आदधात्याद्यैर्घृतैर्जुहोति पुष्यति तस्मै सहस्रमक्षभिर्विचक्षेऽग्ने विश्वतः प्रत्यङ्गसि त्वम् किम् देवेषत्यजयेनश्च कर्थाग्ने पृच्छामि कृत्वा विद्वान् अक्रीडन् क्रीडन् हरिरत्तभेदन् विपर्वसश्च कर्तगामी वासिः विषोचो अश्वान्येदेव नेजारिजीदिभीरसनाभिर्गृभीतान् रक्षते मित्रो वसुभिस्तु जातः समान् वृधे पर्वभिर्वावृधानः। अग्निस्वप्तिम् वाजम् भरम् ददात्यग्निर्वीरम् श्रुत्यम् कर्मनिष्ठाम् अग्निरोदसी विचरत्समञ्जन्नग्निर्नारीम् वीरकुक्षिम् पुरन्धिम् अग्नेरत्नदस्तमिदस्तु भद्राग्निर्महीरोदसी आविवेश अग्निरेकम् चोदयत्समत्स्वग्निर्वृत्राणि दयते पुरूणि अग्निर्हत्यम् जरदः कर्णमाभाग्निरभ्यो निरागधज्जरोधम् अग्निरत्रिम् घर्मवोरक्ष्यदन्तरग्निर्मेधम् प्रजया सृजत्सम् अग्निर्धाद्रवीणम् वीरवेदा अग्निर्वृषिम् यः सहस्राः सनोति अग्निर्दिवि हव्यमाददानाग्नेर्धामानि विभृता पुरुत्रा अग्निमुक्तैर्विरजो विह्वयन्तेऽग्निर्नरो यामानि बाधितासाः अग्निं वयो अन्तरिक्षे वदन्तोऽग्निः सहस्रापरीयाति गोणाम् अग्निं विषयीलते मानुषीर्या अग्निं मनोरो विजाताः अग्निर्गान्धर्वीं पथ्यामृतस्याग्नेर्गव्योतिर्घृताविषत्ता। अग्नये ब्रह्म ऋभवस्तदक्षरग्निम् महामावोचामासुवृत्तिम् अग्ने प्रावजरितारम् यविष्ठाग्ने महिद्रवीणमायजस्व। यजिमा विश्वा भुवनानि यह्वदृढिर्होदान्यसीदत्पितानाः स आशिषा द्रवीणमिच्छमानः प्रथमच्छदवराम् आविवेश। किं स्वीदासीदधिष्ठानमारम्भानम् कथमश्चित् कथासीत् यतो भूमिम् जनयन् विश्वकर्मा विद्यामौर्णोन्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्याम् धमादिसम्पदत्रैर्या वा भूमी जनयन् देव एकाः। किं स्वेद्वनङ्ग उसवृक्षासयतोऽद्या वा पृथिवीनिष्ठचक्षुः मनीषिणो मनसा पृच्छते तदद्यदद्यतिष्ठद्भुवनानि धारयन्। या ते धामानि परमाणि या पमाया मध्यमा विश्वकर्मन्नुते मा शिक्षा सखिभ्यो हविषस्वधावस्वयं यजस्वधन्वम् वृधानः विश्वकर्मन् हविषा वा वृधानः स्वयं यजस्व पृथिवीमुदद्याम्। मुह्यम् त्वन्ये अभितो जनाः इहास्माकम् मघवा सूरिरस्तु वाचस्पतिम् विश्वकर्माणमूतये मनोजुवम् वाजे अद्याहूवेम स नो विश्वानि हवनानि जोषद्विश्वसम्भूरवसे साधुकर्मा। चक्षुषः पिता मनसा हि धीरो घृतमेने अजनन्नं नमामे यदेदन्तारजगन्त पूर्व आदित्या वा पृथिवी अप्रचेताम् विश्वकर्मा विमनाद्विगाया धाता विधाता परमोदसन्दृक् एषामिष्टानि समिषा वदन्ति यत्रा सप्तऋषीन् परयेकमाहुः यो नः पिता जनिता यो विधाता धामानि वेद भुवनानि विश्वा यो देवानाम् नामधा एक एव तं सम्प्रश्नम् भुवनायन्त्यन्या आयजन्तद्रवीणम् समस्मारिषयः पूर्वे जरितारो न भूना असोर्ते सोर्ते रजसि निषत्ते ये भूतानि समकृण्वन्निमानि परो दिवा परयेना पृथिव्या परो देवेभिरसूरैर्यदस्ति कं स्विद्गर्भम् प्रथमम् दध्राभो यत्र देवाः समपश्यन्त विश्वे समिद्गर्भम् प्रथमम् दध्राभो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभावध्येकमर्पितम् यस्मिन् विश्वानि भुवनानि तस्थुः न तम् वेदाधैमान्यद्युष्माकमन्तरम् बभूव निहारेण प्रावृता जल्प्या चासुकृपमुक्थदासश्चरन्ति। यस्ते मन्यो विधद्वज्रसायकसह भोजः पुष्यति विश्वमानुषक् साख्यामदा समार्यम् त्वया युजा सहस्कृतेन सहसा सरस्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्गोता वरुणो जातवेदाः मन्यम् विषयीलते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीः मन्यो तपसस्तवीयान् तपसा युजा विजहि शत्रून् अमित्रः वृत्रः दस्युहा च विश्वावसोऽन्याभरात्पन्नाः त्वम् हि मन्यो अभिभूत्योजा स्वयम्भूर्धामो अभिमादिषाः विश्वदर्शनिस्सहो निःसहावानस्मास्वोजः पृतनासु देहि अभागः सन्नपरेतो अस्मि तव क्रत्वा तविषस्य प्रचेतः धन्वामन्यो अक्रतुर्जिहीलाहम् स्वातनोर्वरदेयाजमेहि। अयन्ते अस्म्युपमे ह्यर्वाम् प्रतीचीनः सहुरे विश्वधारः। अन्यो वज्रिन्नभिमामावृत्सहनावदस्यो मृतवोऽध्यापेः। अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि। जुहोमि ते धरुणम् मध्वो अग्रमुभावुपाम् सुप्रथमाभिभाव। मन्यो सरथमारुजन्तो हर्षमाणासो धृषितामरुत्वः। यज्ञेषवायूधा संसिधानाभिप्रयम् तुलरो अग्निरूपाः। अग्निरेव मन्यात्यषितः हुरे हूतयेधि। हत्वा यशत्रोन्विभजस्व वेदवोजो मिमानो विमृधो नुदस्व। सहस्रमन्यो अभिमादिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून्। उग्रन्ते पाजो नन्वारुरुद्रे वशीवसं नयस एकजत्वम्। एको बहूनामसि मन्यपीडितो विषं विसंयुधये संसीसाधि। अकृत्तरुत्वया युजा वयम् जुमन्तम् घोषम् विजयाय कृण्महे। विशेषकृतिन्द्रयुवानवप्रभो ओस्माकम् मन्यो अधिपा भवेह। प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्संयत आबभूथ। आभूत्या सहजा वज्रसायकसहो बिभर्ष विभूतमुत्तरम्। गत्वा नो मन्यो सहमेध्येधिमहाधनस्य पुरुहूत संसृजि। संसृष्टम् धनमुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः। धियम् दधानाहृदयेषु सत्रवः पराजिदासो अपनिरायन्ताम्। सत्येनोत्तभिधा भूमिः सूर्येणोत्तभिधाद्यौः। ऋतेनादित्यास्तिष्ठन्ति दिवि सोमो अधिसृतः। सोमेनादित्या बलिनः सोमेन पृथिवी मही। अथो नक्षत्राणामेषामुपस्थे सोमाहीतः। सोमम् मन्यते परिवान् यत्सम् बिंसन्त्योषधिम्। सोमय्यम् ब्रह्माणो विदुर्नतस्यास्मादिकश्चन। आच्छद्विधानैर्गुपितो गार्हतैः सोमरक्षितः। ग्राम्णामिच्छृण्वन् तिष्ठसि न ते अस्मादिपार्थिवः। यत्त्वा देव प्रविवन्ति तदाप्यायसे पुनः। वायुः सोमस्य रक्षिता समानाम् मासाकृतिः। ैभ्यासीदनुदेयीनाराशंसीन्योजनी। सूर्याया भद्रमिद्वासो गाथयैति परिष्कृतम्। चित्तीरापुपबर्हणम् चक्षुराभ्यञ्जनम्। योर्भूमिकोश आसीद्यदिरात् सूर्यापतिम्। सोमा आसन् प्रतिधयः पुरीरम् छन्दमोपसः। सूर्याया अश्विनाः वराग्निरासीत् पुरोगमः। सोमो वधूयुरभवदश्विनाः स्थामुभावरा। सूर्याम् यत्पत्ये संसन्तीम् मनसा च पिता ददात्। मनो अस्य अन आसीद्यौरासीदुदच्छतिः। शुक्रावरड्वास्ताम् यदयात् सूर्यागृहम्। ऋक्सामाभ्यामभिहितौ गावौ चेतामनावीतः। श्रोत्रम् ते चक्रे आस्ताम् त्रिविपन्थाश्चराचरः। शुची ते चक्रे जात्याभ्यानो अक्षाहतः। अनो मनस्वयम् सूर्यारोहत्प्रजतिपतिम्। सूर्याया वहतुः प्रागात् सवितायमवासृजत्। अघासो हन्यन्ते गावोऽर्जन्याः पर्युह्यते। यदश्विना पृच्छमानावजातम् त्रिचक्रेण वहतुम् सूर्यायाः। विश्वे देवा अनुतद्वामजानन् पुत्रः पितराववृणीतभूषा। यदयातम् शुभस्पतीमलेयम् सूर्यामुप वैकम् चक्रम् वामासीत् पदेष्ट्राय तस्थतुः। द्वे चक्रे सूर्ये ब्रह्माणऋतुधा। अथैकम् चक्रम् यद्गुहा तदद्धातयद्वीदुः। सूर्यायै देवेभ्यो मित्राय वरुणाय च ये भूतस्य प्रचेदस इदम् तेभ्यो करन्नमाः। पूर्वापरम् च रतो माययैतौ शिशो क्रीडन्तौ परियातो अध्वरम्। विश्वान्यन्यो भुवनाभिचष्ट ऋतो गणनाभिदधज्जायते पुनः। नवो नवो भवति जायमानोऽह्नाम् केतुर्षदामेत्यग्रम्। भागम् देवेभ्यो विदधात्यायन् प्रचन्द्रमास्तिरते दीर्घमायुः। सुखिम् सुखम् सल्बलिम् विश्वरूपम् हिरण्यवर्णम् सुवृथम् सुचक्रम्। आरोहसूर्ये अमृतस्य लोकम् स्योनम् प्रत्येव हतम् कृणुष्व। उदेष्वादपदीपदीखे एषा विश्वावासम् नमसा गीर्भिरेण। अन्यामिच्छ विदृढदम् भागो जनिषातस्य विद्धि। उदीर्ष्वादो विश्वावसो नमसेणामहे त्वा। अन्यामिच्छ प्रभर्व्या हंसम् जायाम् पत्यासुज। अनक्षरा ऋजवः सन्तु पन्थायेभिः सखा योजन्ति नो वरेयम्। समर्यमासम् भगो नो निनीयात् सञ्जास्पत्यम् सुयमामस्तु देवाः। तत्त्वा मुञ्चामि वरुणस्य पासाद्येन त्वा बद्धाः सविता सुसेवाः। ऋतस्य योनौ सुकृतस्य लोके रिष्टान् त्वा सहपत्या दधामि। प्रेतो मुञ्चामि सुबद्धाममुदस्करम्। यथेयमिन्द्रमेढ्ढः सुपुत्रा सुभगासति। पूषात्वेदो नायतुहस्तगृह्याश्विना त्वा प्रवाहतामृथेन। गृहान् गच्छ गृहपत्नी यथासो वसिनी त्वम् विदधमावदासि। इह प्रियम् प्रजया ते समृध्यतामस्मिन् गृहे गार्हपत्याय जागृहि। येनापत्या तन्वा हंसम् सृजस्वाधाजिव्री विदधमावदासः। नीललोहितम् भवति कृत्या शक्तिर्यज्यते। ये धन्ते अस्या ज्ञातयः पतिर्बन्धेषु बध्यते। परादेयितामूल्यम् ब्रह्मभ्यो विभजावसु। कृत्यैषा पद्मती भूत्या जाया वीसते पतिम्। श्रीरातनोद्भवति रुषति पापया मुया। पतिर्यद्वध्वो वाससा स्वमङ्गमभिधित्सते। ये बध्वश्चन्द्रम् वहतुम् यक्ष्मायन्ति जनादनो। पुनस्तान् यज्ञिया देवानयन्तु यदागताः। मावीदन् परिपन्थिनो य आसीदन्ति सम्पति। सुगेभिर्दुर्गपदी तापभद्रान्तरादयः। सुमङ्गलीरियम् वधूरिमाम् समेतपश्यत। सौभाग्यवस्यै दत्त्वा याथास्त्वम् विपरेतन। दृष्टमेतत्कटुकमेतदपाष्टवद्विषवन्नैतदत्तवे। सूर्यायो ब्रह्मा विद्यात् स यद्वाधूयमर्हति। आससनम् विशसनमथो अधिविकर्तनम्। सूर्यायाः पश्य रूपाणि तानि ब्रह्मा सुसुन्धति। गृह्णामि ते सौभगत्वाय हस्तम् मया पत्या जगदष्टिर्यशासाः। भगो अर्यमासपिता पुरम् धर्मह्यम् वा दुर्गार्हपत्याय देवाः। ताम् पूषन् क्षिपतमामेरायस्य यस्याम् बीजम् मनुष्या आवपन्ति। या न ऊरू उशती विश्रयाते यस्यामुशन्तः प्रहरामसेपम्। तुभ्यमग्रे पर्यवहन् सूर्याम् वहतुना सह पुनः पतिभ्यो जायाम् दा अग्ने प्रजया सह पुनः पत्नीमग्निरदादायूषा सह वर्चसा। दीर्घायुरस्यायः पतिर्जीवादिशरदः शतम्। सोमः प्रथमो विविदे गन्धर्वो विविद उत्तरः। तृतीयो अग्निष्टे पतिस्तुरीयस्ते मनुष्यजाः। सोमो ददद्गन्धर्वाय गन्धर्वो दददग्नये। रयिम् च पुत्रांश्चादादग्निर्मह्यमथो इमाम्। इहैव स्तम्मावियौष्टम् विश्वमायुर्व्यश्नुतम्। क्रीडन्तौ पुत्रैर्नप्त्रिभिर्मोदमानौ स्वे गृहे। आनः प्रजाम् जनयतु प्रजापतिराजरसाय समानत्वर्यमा। अधुर्मङ्गलेः पतिलोकमावीशसन्नो भवद्विपदे सञ्चतुष्पदे। अघोरचक्षुरपदिघ्नेधि शिवा पशुभ्यः सुमनाः सुवत्साः। धीरसोर्देवकामास्यो नासन्नो भवद्विपदे सञ्चतुष्पदे। इमाम् त्वमिन्द्रमेध्वस्तु पुत्राम् सुभगाम् कृणु। दशास्याम् पुत्रानादेहि पतिमेकादशङ्क्रीधि। सम्राज्ञे श्वशूरे भव सम्राज्ञे श्वश्वाम् भव। अनान्तरि सम्राज्ञी भव सम्राज्ञी अधिदेवृषु। समञ्जन्तु विश्वे देवाः समापो हृदयानिनौ। सम्मातरिश्वासम् धाता समुदेष्ट्री दधातु नौ। विगिजोदशक्षतमेन्द्रम् देवमामं सदा। यत्रावददृढागाभिरर्यः पुष्पेषु मत्सराविश्वस्मादिन्द्रमुत्तरः। पराहीन्द्रधावासि वृषाकभेरदिव्यचीः। नो अह प्रविन्दस्यन्यत्र सोमाभीतये विश्वस्मादिन्द्रमुत्तरः। किमयम् त्वाम् वृषाकभिश्चकारहरितो मृगः। यस्मागिरस्य सीदुन्वा अर्यो वा पुष्टिमद्वसु विश्वस्मादिन्द्रमुत्तरः। यमिमम् त्वम् वृषाकपिम् प्रियमिन्द्राभिरक्षसि। स्वान्वस्य जम्भिषदपि कर्णे वराहयुर्विश्वस्मादिन्द्रमुत्तरः। प्रियातष्टानि मे कपिर्व्यक्ताव्यदूदुषत्। शिरोन्वस्य राविषम् न सुगम् दुष्कृते भुवम् विश्वस्मादिन्द्रमुत्तरः। नमः श्रीसु भरत्तरा न सुयासूतरा भुवत्। नमः प्रदिच्यवीयसी न सत्युक्ष वीयसी विश्वस्मादिन्द्रमुत्तरः। उभे अम्बसुलाभिगे यथेवाङ्गभविष्यति। भसन्मे अम्बदक्षी मे शिरो मे वीवहृष्यति विश्वस्मादिन्द्रमुत्तरः। किं सुबाहो स्वङ्गुरे प्रदृष्टो पृथुजाघने। किं सूरपत्निनस्तमभ्यमेषु विडाकविं विश्वस्मादिन्द्रमुत्तरः। अवीरामिव मामयं सरारुरभिमन्यते। उदाहमस्मि वीरनीन्द्रपत्नी मरुत्सखा विश्वस्मादिन्द्रमुत्तरः। संहोत्रम् स्म पुराणारी समानम् वावगच्छति। देधार्हस्य वीरणीन्द्रपत्नी महीयते विश्वस्मादिन्द्रमुत्तरः। इन्द्राणीमासनादेषु सुभगामहमश्रवम्। ह्यस्य अपरम् जनजरसामराते पतिर्विश्वस्मादिन्द्रमुत्तरः। नामिन्द्रानिरारणसख्यर्वृडागापेर्वृते। यस्येदमप्यम् हविप्रियम् देवेषु गच्छति विश्वस्मादिन्द्रमुत्तरः। वृषाकपालिरेव दिसुपुत्रादुशुश्रूषे। गदत्त इन्द्रभुक्षणः प्रियङ्कादित्करम् कविर्विश्वस्मादिन्द्रमुत्तरः। उष्णो हि मे 15 साकम् वदन्ति 20। उताहमद्वितीव यदुभा कुक्षी प्रीणन्ति मे विश्वस्मादिन्द्रमुत्तरः। ऋषभो न दिग्मशृङ्गोऽन्तर्योधेषु रोरुवते मन्तस्त इन्द्रसंहृते यन्ते सुनोति भावयुर्विश्वस्मादिन्द्रमुत्तरः। न शेषे यस्य रम्बतेऽन्तरा सख्या आकप्रेते सेधीशेयस्य रोमसंनिषेजुषो विजृम्भते विश्वस्मादिन्द्रमुत्तरः। न शेषेयस्य रोमसंनिषेजुषो विजृम्भते सेधीशेयस्य रम्बतेऽन्तरा सख्या आकभृद्विश्वस्मादिन्द्रमुत्तरः। अजमिन्द्रवृडागाभिः परस्वन्तम् हतम् वीदते असिम् सूनान्नवम् चरुमादेधस्य नाचीतम् विश्वस्मादिन्द्रमुत्तरः। अयमेमि विचाकसद्विचिन्वन्दासमार्यम् पिबामिवागसत्त्वनोऽभिधीरमजाकशम् विश्वस्मादिन्द्रमुत्तरः। धन्व च यत्क्रन्दत्रम् जगति श्वित्ताभियोजना नेदीयसो वृषा कपेस्तमेषि गृहाङ्गुपविश्वस्मादिन्द्रमुत्तरः। पुनरेहि वृषा कपे सुभिता कल्पयामहै एष स्वप्रणम् सनोस्तमेषि पथा पुनर्विश्वस्मादिन्द्रमुत्तरः। यद्दुञ्जो वृषा कपे गृहमिन्द्राय गन्तन क्वा अस्य पुल्वघो मृगः कमगञ्जनयोपनो विश्वस्मादिन्द्रमुत्तरः। परिसर्हनाम मानवी साकम् ससूपविंशतिम् भद्रम् भरत्यस्या अभोज्यस्या उदरमाम यद्विश्वस्मादिन्द्रमुत्तरः। रक्षोहणम् वाजिनमाजीघर्मिमित्रम् प्रथिष्टमुपजामि शर्म शिशानो अग्निः क्रतुभिः समिद्धः स नो दिवासरिणः पातु रक्तम्। अयोदांश्रो अर्चिषा यातु दानानुपस्पृश जातवेदः समिद्धः। आजिह्वयामूरदेवान् रभस्वक्रव्यादो वृत्तविधस्वासन् उभोभयाभिन्नुपदेहितंष्ट्रा हिंसस्विशानो वरम् परम् च उदान्तरिक्षे परीयाहि राजञ्जम्भैः सन्धेह्यभियातुधानान्। यज्ञैर्षो सन्नममानो अग्ने वाचा शल्याम् असनेभिर्दिहानः ताभिर्विद्यहृदये यातुधानान् प्रतीचो बाहोन् प्रतिभङ्गेषाम्। अग्ने त्वजम् यातुधानस्य भिन्दिहिंसासनिर्हरसाहन्त्वेनम् प्रपर्वाणि जातवेदस्विनीः क्रव्यात्र विष्णुर्विचिनोतु वृत्रम्। यत्रेदानीम् पश्यसि जातवेदस्तिष्ठम् तमग्न उत वाचरन्तम् यद्वान्तरिक्षे पथिभिः पतन्तम् तमस्ताभिध्य सर्वाशिशानः। उतालब्धाम् स्मृणिः जातवेद आलेभाना वृष्टिभिर्जातुधानात्। अग्ने पूर्वो निजहि शोषूचान आमादाक्षिङ्गास्तमदन्त्वेनीः। नः प्रब्रूहि यतमस्सो अग्नेयो यातुधानो ययिदम् कृणोति। तमारभस्व समिधाय विष्टनिचक्षसश्चक्षुषे रन्धयैनम्। तीक्ष्णेनाग्ने चक्षुषा रक्ष यज्ञम् प्राञ्चम् वसुभ्यः प्रणय प्रचेतः। हिंस्रम् रक्षांस्यभिसोऽसूदानम् मा त्वा दभन्याधानानुचक्षः। ऋचक्षा रक्षः परीपस्य भिक्षुतस्य त्रीणि प्रतिशृणीह्यग्रा। तस्याग्ने वृष्टिर्हरसा शृणीहि त्रेधामूलम् यातुधानस्य वृश्च। त्रिर्यातुधानः प्रसीदन्तये त्रितम् यो अग्ने अमृतेन हन्ति। तमर्चिषा स्फूर्जयम् जातवेदस्तमक्षमेनम् गृणतेन वृन्धि। तदग्ने चक्षुः प्रतीधेहि रेभे स फारुजम् येन पश्यसि यातुधानम्। अथर्ववज्ज्योतिषा दैव्येन सत्यम् धूर्वन्तमजितम् योष। यदग्ने अद्य मिथुना सपातो यद्वाचस्तृष्टम् जनयन्तरेभाः। मन्योर्मनसः सरव्या आजायते यातया विध्यहृदये यातुधानान्। पराशृणीहि तपसा यातुधानान् परा अग्ने रक्षो हरसा शृणीहि। परार्चिषामूरदेवान् शृणीहि परा सुदृपो अभिशोऽसूजानः। पराद्यदेवावेदिनम् श्रेणन्त प्रत्यगेनम् सपथायन्तु दृष्टाः। वाचास्तेनम् सरवरिच्छन्तु मर्मन् विश्वस्यैकप्रसीतिम् यातुधानाः। यः पौरुषेयेन क्रविषा समन्ते यो अश्वेन पशुना यातुधानाः। यो अज्ञायाभरति क्षीरमग्ने तेषाम् शीर्षाणि हरसापि वृश्च। संवत्सरीणम् पयापुश्रियायास्तस्य वासीद्यातुधानो मृदक्षः। ीयूषामग्ने यदवस्तिदृत्सात्तम् प्रत्यञ्च मर्चिषा विद्यमर्मन्। विषङ्गमाम् यातुधानाः पिबन्त्वा वृश्चन्तामदीदये दुरेवाः। परैनाम् देवः सविता दधातु परा भागमोषधीनाम् जयन्ताम्। सनादग्ने मृणसि यातुधानाम् नत्वा रक्षांसि पृतनासु जिज्ञुः। अनुदह सहमूराम् क्रव्यादो माते हेत्यामुक्षत दैव्यायाः। त्वन्नो अग्ने अधरादुदक्ता त्वम् पश्चादुदरक्षा पुरस्तात्। प्रतिपेते अजरासस्तपिष्ठा अघसम् संसोऽशोचतो दहन्तु। पश्चात् पुरस्तादधरादुदक्तात् कविः काव्येन परिपाहि राजन्। सखे सखायमजरो जनिम्नेऽग्ने मर्तामर्त्यस्त्वन्नाः। परित्वाग्ने पुरम् वयम् विप्रम् सरस्य धीमहि। नृषद्वर्णम् दिवे दिवे हन्तारम् भङ्गुरावताम्। विषेण भङ्गुरावतः प्रतिष्मरक्षसोदः। अग्ने दिग्मेन शोचिषातपूरग्राभिर्वृष्टिभिः। प्रत्यग्ने मिथुनादहयादुधानाः किमीदिनाः। सन्त्वासितामि जागृह्यदब्धम् विप्रमन्मभिः। प्रत्यग्ने हरसाहरशृणीः विश्वतः प्रति। यातुधानस्य रक्षसो बलम् विरुज वीर्यम्। अविष्पान्तमजरम् सर्वितीति विस्पृश्याहूतम् जुष्टमग्नौ। तस्य धर्माणे भुवनाय देवा धर्मानेकम् स्वधया पप्रथन्त। कीर्णम् भुवनम् तमसापगूढमा विश्वरभवज्जाते अग्नौ। तस्य देवा पृथिवीद्यौ हृदापोराणयन्नोषधीः सख्ये अस्य। देवेभिर्वेदितो यज्ञियेभिरग्निम् स्तोषान्यजरम् बृहन्तम्। यो भानुना पृथिवीम् जामुते मामाः तथा नरोदसी अन्तरिक्षम्। यो होदासीत् प्रथमो देवजुष्टोऽयम् समाञ्जन्नाद्येनावृणानाः। सपदत्रीत्वरम् स्राजगद्यच्छ्वात्रमग्निराकृणोज्जातवेदाः। यज्जातवेदो भुवनस्य मूर्धन्नतिष्ठो अग्ने समरोचनेन। तन्त्वा हेममतिभिर्गीर्भिरुक्तैः स यज्ञयो अभवो रोदसिप्राः। मूर्धा भुवो भवति नक्तमग्निस्ततः सूर्यो जायते प्रातरुद्यन्। मायामूर्यज्ञानामेतामपो यत्तो निश्चरति प्रजानन्। निषेण्यो यो महिना समिद्धो रोचरदिवियो निर्विभावाः। तस्मिन् अग्नौ सूक्तपाकेन देवा हविर्विश्वाजुहवस्तनूपाः। सूक्तपाकम् प्राथममादिरग्निमादिग्धविराजनयन्त देवाः। स येषाम् यज्ञो अभवस्तनोपास्तम् जौर्वेदतम् पृथिवीतमापाः। तम् देवासो जनयन्ताग्निम् यस्मिन्नाजोहवर्भुवनानि विश्वाः। सो अद्युषा पृथिवीम् यामुदे मामृजूयमानो अतपन्महित्वा। सोमेन हि दिवि देवासो अग्निमजीजनम् छत्तिभिरोदसि प्राम्। तमो अगृण्वन् मेधा भुवेकम् सवोषधीः पतति विश्वरूपाः। यदेते रमदधुर्यज्ञियासो दिवि देवाः सूर्यमादिदेयम्। यदा च विष्णो मिथुना बभूतामादित्रापश्यन् भुवनानि विश्वा। विश्वस्माग्निम् भुवनाय देवा वै स्वानरम् केतुमह्नामगृह्णन्। आयस्तदा नो नसो विभातीरपो पूर्णोदितमो अर्चिषायन्। वैश्वानरम् कवयो यज्ञियासोऽग्निम् देवा जनयन्नजुर्यम्। नक्षत्रम् रत्नममीनश्च ऋष्णियक्षस्याध्यक्षम् दभिषम् बृहन्तम्। वैश्वानरम् विश्वहादीदिवान् सम्मन्त्रैरग्निम् कविमच्छा वदामः। यो महिम्ना परिबभूवोर्वीकावस्तादुददेवः परस्तात्। ते श्रुति अशृणवम् विदेनामहम् देवानामुदमत्यानाम्। ताभ्यामिदम् विश्वमेतत्समेति यदन्तरा पितरम् मातरम् च। द्वे समीची बिभृतश्चरम् तम् शीर्षतो जातम् मनसा विमृष्टम्। स प्रत्यङ् विश्वाभुवनानि तस्थापप्रयच्छन्तरनिर्भ्राजमानः। यत्रापदे ते अवरः परश्च यज्ञन्योः कतरो नो विवेद। आसे गुरित्सधमादम् सखायो नक्षन्त यज्ञम् क इदम् विवोचत्। कत्यग्नयः कति सूर्याः कत्युषा कत्विस्वितापाः। नोपस्मिजम् वः पितरो वदामि पृच्छामि वः कवयो विद्मनेकम्। यावन्मात्रमुषसो न प्रतीकम् सुपर्णो गोपसते मातरिश्वः। आवद्दधात्युपयज्ञमायन् ब्राह्मणो दुरवरो निषीदन्। इन्द्रम् स्तवानृतमम् यस्य मह्नावीपबाधे रोचना विद्मो अन्तान्। आयः पप्रौ चर्षणी धृद्वरोभिः प्रसिन्धुभ्यो निरिचालो माहित्वा। ससूर्यः पर्युरोपरांस्येन्द्रो ववृत्वाद्रथ्येव चक्रा। अतिष्ठन्तमपस्या अन्नसर्गम् कृष्णातमांसि त्विष्या जघान। समानमस्मा अनपावृतचक्ष्मया दिवो असमम् ब्रह्मणव्यम्। यः पृष्ठे भजनीमान्यर्य इन्द्रस्तिकायनसखाय मीषे। इन्द्राय गिरो अनीशितसर्गा अपप्रेरयम् सकारस्य बुध्नात्। यो अक्षेणेव चक्रिया सजीभिर्विश्वस्तस्तम्भ पृथिवीभुतद्याम्। आपान्तमन्यत्रिबलप्रभर्माधुनिःशिमीवाञ्छरुमाङ्गृजीषी। सोमो विश्वान्यतसावनानि नार्वागिन्द्रम् प्रतिमानानि देभुः। न यस्यद्या वा पृथिवी न धन्वनान्तरिक्षम् नाद्रायः सोमो अक्षाः। यदस्य मन्युरधनीयमानः शृणाति वेलुरुजति स्थिराणि। जघानवृत्रम् स्वधिर्वणेव रोजपुरो अनदन्न सिन्धून्। विभेदगिरिर्नमहिन्न कुम्भमागा इन्द्रो अगृणदस्वयुग्भिः। त्वम् हत्यद्रिनजायन्द्रधीरोऽसिर्न पर्ववृजिना श्रीनासि। प्रये मित्रस्य वरुणस्य धामयुजम् न जना मिनन्ति मित्रम्। प्रजे मित्रम् प्रार्यमनम् दुरेवा प्रसङ्गिरः प्रवरुणम् वियन्ति। ज्ञा अमित्रेषु पथमिन्द्र। इन्द्रगुम् वृषम् वृषाणमरुषम् सीसीः। इन्द्रो दिव इन्द्र ईशे पृथिव्या इन्द्रो अपामिन्द्र इत्पर्वतानाम् इन्द्रो वृधामिन्द्र इन्मेधीराणामिन्द्रः क्षेमे योगे हव्य इन्द्राः। प्राक्तुभ्य इन्द्रः प्रवृधो अहभ्यः प्रान्तरिक्षात् प्रसमुद्रस्य धासेः। प्रवातस्य प्रथसः प्रज्मो अन्तान् प्रसन्धुभ्यो निरिते प्रक्षितिभ्यः। रसोऽसु जत्यागुणसोमकेतुरसिन्वाते वर्ततामिन्द्रहेतिः। अस्मेव विद्य दिवासृजानस्तपिष्ठेन हेषसा द्रोघमित्रान्। अन्वहवासान्वेद्वनान्यन्वोषधीरनुपर्वतासः। अन्विन्द्रम् रोदसीवावसाने अन्वापो अजिहतजायमानम्। कर्हि स्वित्साद इन्द्रचेत्यासदघस्य यद्भिनतो रक्षयेषत्। मित्रकृभो यच्च सनेन गावः पृथिव्या आभृगमुयासयन्ते। शत्रूयन्तो अभियेनस्तदस्त्रेमयुव्राधन्तवो गणास इन्द्र। अन्धेनामित्रास्तमसा सजन्ताम् सुज्योतिषो अग्नभस्ताम् अभिष्योः। पुरोणिहित्वा सवनाजनानाम् ब्रह्माणि मन्दम् गणतामृषीणाम्। इमामाघोषन्नवसासहोतिम् तिरो विश्वाम् अर्चतो याह्यर्वाङ्। देवाते वयमिन्द्रभुञ्जतीनाम् विद्यामसुमतीनाम् नवानाम्। विद्यामवस्तोरवसा गृणन्तो विश्वामित्रा उतत इन्द्रनूनम्। सुनम् भूवेम मघवानमिन्द्रमस्मिन् भरे नृतमम् वाजसातौ। शृण्वन्तमुग्रमूदये समत्सघ्नन्तम् वृत्राणि सञ्जितम् धनानाम्। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। स भूमिम् विश्वतो भृत्वात्यतिष्ठद्दशाङ्कुलम्। पुरुष एवेदम् सर्वम् यद्भूतम् यच्च भव्यम्। उदामृतत्वस्येषा नो यदन्नेनातिरोहति। एतावानस्य महिमातो ज्यायांश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि। त्रिपादोर्ध्वौदैत्पुरुषः पादोऽस्येह भवत्पुनः। ततो विष्णुम् व्याक्रामत्साधनानशने अधि। तस्मात् विराळजायत विराजो अधिपूरुषः। स जातो अत्यरिच्यत पश्चाद्भूमिमसो पुरः। यत्पुरुषेण हविषा देवायज्ञमतम् वत। वसन्तो अस्यासीदाज्यम् ग्रीष्मयुद्धः शरद्धविः। संयज्ञम् बलिभिः प्रोक्षन् पुरुषम् जातमग्रतः। तेन देवाः यजन्त साध्यार्यायश्च ये। तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषदाज्यम्। पशून्तांश्चक्रे वायव्याः नारण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे। छन्दांसि जज्ञिरे तस्माद्यजस्तस्मादजायत। तस्मादश्वाः अजायन्त एकेचो भयाददः। गावो हजज्ञिरे तस्मात् जाताः जावजाः। यत्पुरुषम् विदधुःखदिशाम् व्याकल्पयन्। मुखम् किमस्य गौ बाहू गावूरूपादाः उच्येते। ब्राह्मणस्य मुखमासीत् बाहूराजन्यः कृतः। ऊरोदरस्य यद्वैश्यः पद्भ्याम् शूद्रो अजायत। चन्द्रमामनसो जातश्चक्षोः सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत। पद्भ्याम् भूमिर्दिशश्रोत्रात्तथा लोकान् अकल्पयन्। सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः। देवा यद्यज्ञन्तम् बाणामबध्नन् पुरुषम् पशुम्। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। ते हनाकम् महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः।